कपिमुखं हृदि पातु भालन्नारसिंहकः गदाहस्तं च गरुडः पातु पृष्ठं महेश्वरः हयग्रीवश्च मां पातु सर्वाङ्गे सर्वसिद्धिदः वने रणे शत्रुमध्ये अग्रे पृष्ठे तथा परे पञ्चमुख हनुमान पातु सर्वत्र सर्वदा मम रामदूताभयं देहि शत्रुं संहर्तकं परम् हनुमान् रक्षमान् नित्यम् उत्तरायां प्रजापतिः इन्द्रजालं विनाशाय चोरव्यघ्रादिके भयम् नासिकायां पवनपुत्रः मुखं पातु महासुरः जिह्वायां वानरः पातु कर्णयोरश्ववक्त्रकः कण्ठं